सर्वेषां सुप्रभातं। नमो नमः। अद्य माननीय प्रधानमन्त्रिणः श्री नरेन्द्र मोदी महोदयस्य एकं सन्देशं श्रावयितुमिच्छामि। अयि भोः मित्राणि, कोटिसंख्याकाः महिलाः लक्षाधिकारिण्यः। अस्मिन् अथवा अस्यां दशाब्दौ महिलानां नाम्ना सम्पदः न सन्तीति कारणतः ताः कोशस्थानके अथवा ब्याङ्क् मध्ये ऋणं न प्राप्नुवन्ति। प्राचीनकाले दशाब्दौ तनयरूपेण भ्रातृरूपेण च महिलानां प्रयोजनानां दृष्ट्या निर्णयान् स्वीकुर्वन्ति स्म। विगतदशवर्षेषु कोटिसंख्याकाः महिलाः लक्षाधिकारिण्यः कृतवन्तः आस्म, अर्थात् लखपति दीदी इति माध्यमेन स्वयं सहायकवृन्देषु स्थितवत्यः ताः सर्वाः लक्षात्मकम् आयम् अर्जयन्ति इति प्रधानमन्त्री श्री नरेन्द्र मोदी महोदयः न्यगदत्। अतः यत्र महिलानां कृते स्वाधिकारः भवति, तेषाम् अधिकाराणां रक्षणं भवति, तस्य देशस्य पुरोगतिः सत्वरं जायते, शीघ्रं भवति, सम्यक् भवति इति अभिप्रायः। नमो नमः। जयतु भारतं, जयतु संस्कृतं। पुनः मिलामः।